इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। केन्द्रीय महिला अथ बालविकास मन्त्री स्मृति ईरानी अद्य नवदिल्ल्यां प्रधानमन्त्री राष्ट्रिय बाल पुरस्कारेण सम्मानितैः बालैः सह मेलनं कृतवती। सहैव प्रधानमन्त्री नरेन्द्र मोदी अपि एतैः सह मेलनं कृतवान्। मिस्रस्य राष्ट्रपतिः अब्देल फतेह अल सिसी अद्य भारतस्य त्रिदिवसीय यात्रामधिकृत्य नवदिल्लीं प्राप्स्यति। पूर्वी नागालैण्ड विधायक संघः इत्यनेन आगामिषु नागालैण्ड राज्यस्य विधानसभा निर्वाचनेषु भागग्रहणार्थं निर्णयो स्वीकृतः। ऋतुविभागेन आगामिषु पञ्चदिवसेषु हिमाचल प्रदेशे जम्मू कश्मीरे च अल्प मध्यम हिमपातस्य पूर्वानुमानं कृतमस्ति। अपि च सानिया मिर्जा रोहन बोपन्ना च अद्य मेलबर्ने ऑस्ट्रेलियन ओपन टेनिस क्रीडा द्वन्द्वे मिश्रित युगल श्रेण्याः उपान्त्यचक्रं प्राप्तवन्तौ। अथ वार्ताः विस्तरेण। केन्द्रीया महिला अथ बालविकास मन्त्री स्मृति ईरानी अद्य नवदिल्ल्यां प्रधानमन्त्री राष्ट्रिय बाल पुरस्कारेण सम्मानितैः बालक बालिकाभिः तेषाम् अभिभावकैः च सह मेलनं कृतवती। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं नवदिल्ल्यां स्वकीय निवासे पुरस्कारेण सम्मानितैः बालक बालिकाभिः सह मेलनं कृतवान्। ध्यानास्पदं वर्तते यत् राष्ट्रपति द्रौपदी मुर्मू वर्या ह्यः 11 बालक बालिकाभ्यः राष्ट्रिय बाल पुरस्कारं प्रदाय तेषां सम्मानं कृतवती। कला संस्कृति वीरता नवाचार समाजसेवा क्रीडा क्षेत्रे असाधारणोपलब्धिं प्राप्तुं च बालक बालिकाभ्यः एषः पुरस्कारः प्रदत्तः। एतेषु पुरस्कार प्राप्तवतेषु 11 राज्याणां केन्द्रशासित प्रदेशानां च 6 बालकाः 5 बालिकाः सम्मिलिताः सन्ति। प्रत्येक पुरस्कृत बालाय पदकेन सह 1,00,000 रूप्यकाणि प्रमाणपत्राणि च प्रदत्तानि। पुरस्कृत बालक बालिकासु केरलस्य आदित्य सुरेशः, छत्तीसगढ़स्य आदित्य प्रताप सिंह चौहानः, दिल्लीतः अनुष्का जौली, जम्मूकश्मीरस्य हनाया निसार, आन्ध्रप्रदेशस्य कोला गाटला अलाना मीनाक्षी, तेलंगानायाः एमवी गौरवी रेड्डी, कर्णाटकस्य ऋषि शिव प्रसन्ना चेत्यादयः सम्मिलिताः सन्ति। सहैव महाराष्ट्रस्य रोहन रामचन्द्र बाहिरः, ओडिसायाः संभव मिश्रा, गुजरातस्य सौरजित रंजित कुमार खैरे इत्येतैः सह असमस्य श्रेया भट्टाचार्या अपि पुरस्कृता जाता। केन्द्रीय महिला अथ बाल विकास मन्त्री स्मृति ईरानी, राज्यमन्त्री डॉ मुंजापारा महेन्द्रभाई चापि पुरस्कार समारोहे उपस्थितौ आस्ताम्। अस्मिन् अवसरे केन्द्रीय मन्त्री स्मृति ईरानी राष्ट्रिय बाल पुरस्कार सम्मानितानां बालक बालिकानां प्रशंसां कृतवती। मिश्रस्य राष्ट्रपतिः अब्देल फतेह अल सिसी अद्य भारतस्य त्रिदिवसीय यात्राम् अधिकृत्य नवदिल्लीं प्राप्स्यति। राष्ट्रपतिः सिसी भारतस्य 74वें गणतंत्र दिवस समारोहे मुख्यातिथित्वेन भागं भजिष्यति। तेन सह पंचमन्त्रिणः, उच्चाधिकारिणः, एकोच्चस्तरीयः शिष्टमण्डलः चापि आगच्छन्ति। अवधेयं यत् मिश्रस्य राष्ट्रपतिः गणतंत्र दिवसे प्रथमवारं मुख्यातिथित्वेन आमन्त्रितः अस्ति। मिश्रसेनायाः एकं सैन्यदलम् अपि गणतंत्र दिवसे भागं भजिष्यति। इतः पूर्वं मिश्रस्य राष्ट्रपतिः 15-2000 अक्टूबर मासे तृतीये भारत अफ्रीका मञ्च शिखर सम्मेलने भागं गृहीतुं अथ च 16-2000 सितम्बर मासे राजकीय यात्रायां भारतम् आगतवान्। भारत मिश्र देशौ अस्मिन् वर्षे स्वराजनैतिक सम्बद्धानां 75वें स्थापना दिवसं मन्येते, यः मिश्र राष्ट्रपतिनः राष्ट्रपति भवने भव्य स्वागतं करिष्यते। राष्ट्रपति द्रौपदी मुर्मू वर्या सायंकाले राष्ट्राध्यक्षस्य सम्माने राजकीय भोजस्य नेतृत्वं करिष्यति। राज्यस्य पूर्वी जनपदानां एकेन मञ्चेन पूर्वी नागालैण्ड विधायक संघः इत्यनेन आगामिषु नागालैण्ड राज्यस्य निर्वाचनेषु भागग्रहणार्थं निर्णयोः स्वीकृतः। विधानसभा निर्वाचनेषु भागं ग्रहीतुं एषः निर्णयः पूर्वी नागालैण्ड विधायक संघेन रविवासरे आपदुपवेशने स्वीकृतः।
नागालैंड राज्ये फरवरी मासस्य 27 दिनांके नूतन विधानसभायाः निर्वाचनाय मतदानं भविष्यति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयम् कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मू त्रयोदशतम मतदात्री दिवसावसरे श्वः नवदिल्ल्यां 20-शत-22-तमीय राष्ट्रिय पुरस्कारान् प्रदास्यति। एषः पुरस्कारः तेभ्यः मतदातृभ्यः समर्पितः अस्ति यैः मतदान प्रक्रियायां सम्मिल्य स्वीय मताधिकारस्य प्रयोगः क्रियते। अस्य वर्षस्य विषयः अस्ति मतदान सदृशं न किमपि, अवश्यमेव मतदानम् अहं करिष्ये। निर्वाचनायोगेन कथितमस्ति यत् राष्ट्रिय सर्वश्रेष्ठः मतदानाभ्यास पुरस्कारः तेभ्यः राज्यस्य जनपदस्य च अधिकारिभ्यः प्रदास्यते यैः गतवर्षे निर्वाचनावधौ उत्कृष्ट प्रदर्शनं विहितमासीत्। उत्तरप्रदेशेन अद्य स्वकीयः स्थापना दिवसः मान्यते। 18-उत्तर-2000तमाब्दात् स्थापना दिवस कार्यक्रमः दिवसत्रयाय मान्यते। अपि च अस्मिन् कार्यक्रमे सर्वे प्राशासनिक विभागाः भागं भजन्ति। अस्मिन् अवधौ जनवरी मासस्य 26-दिनांकं यावत् राज्ये विविध कार्यक्रमाः भवन्ति। अस्मिन् वर्षे उत्तरप्रदेश दिवसः निवेश आजीविकयोः विषयोः प्रामुख्येन केन्द्रितः अस्ति। प्रदेशस्य मुख्य सचिवः दुर्गा शंकर मिश्रः प्रोक्तवान् यत् उत्तरप्रदेश दिवसस्य राज्यस्तरीय कार्यक्रमाः लखनऊ जनपदस्य अवध शिल्पग्रामे, नोएडा जनपदस्य नोएडा शिल्पग्रामे च भविष्यन्ति। अस्मिन् अवसरे सर्वेषु कार्यक्रमस्थलेषु उत्तरप्रदेश राज्यस्य स्थापनायाः आरभ्य साम्प्रतं यावत् प्रदेशस्य विकास यात्रा सम्बद्धानां प्रदर्शनीनाम् आयोजनम् अपि करिष्यते। केन्द्रीय स्वास्थ्य मन्त्री मनसुख मांडविया नवदिल्ल्यां राष्ट्रिय आपद चिकित्सोपक्रम दलस्य उद्घाटन सत्रं सम्बोधयन् उक्तवान् यत् प्रशासनम् आपदकाले स्वास्थ्य सम्बद्ध क्षेत्रे आवश्यकतासु च स्वीय प्रबन्धक्षमतां सुदृढीकर्तुं प्रतिबद्धम् अस्ति। सः अवदत् यत् सर्वादौ देशे निवसतां समुदायानां आपद निवारणे साहाय्यं भविष्यति। केन्द्रीय पेट्रोलियम प्राकृतिक वात मन्त्री हरदीप सिंह पुरी प्रोक्तवान् यत् पूर्वोत्तर क्षेत्रम् उच्च विकासोपधिम् आनेतुम् ऊर्जा क्षेत्रे सर्वदा प्रधानमन्त्री नरेन्द्र मोदी प्राथमिकताम् अददात्। यः गुवाहट्यां पत्रकारैः सह संवादं कुर्वन् केन्द्रीय मन्त्री उक्तवान् यत् अस्मिन् क्षेत्रे नैकासु परियोजनासु बृहत्तम परियोजनासु च कार्यान्वयनं भविष्यति। तेन प्रोक्तं यत् तस्मात् पूर्वमेव असमराज्ये 7 जैविन्धन परियोजनाभ्यः स्वीकृति प्रदत्ता अस्ति। एतासु बृहत्तमा परियोजना मंगलदयी जनपदे आगमिष्यति। हरदीप सिंहपुरी भारतस्य ऊर्जा सप्ताहोपलक्ष्ये असमराज्यस्य द्विदिवसीय यात्रायाम् अस्ति। विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयिनः समकालीन वैश्विक परिदृश्यस्य अतिसूक्ष्म विकसितम् अभिज्ञानम् आसीत्। वाजपेयीवर्यः भारतस्य संयुक्तराज्यामेरिकया सह सम्बन्धानां परिणतौ साहाय्यं कृतवान्। डॉ जयशंकरः यः तृतीये अटल बिहारी वाजपेयी स्मृतिवाख्याने एतद् अवदत्। ऋतुविभागेन आगामिषु 5 दिवसेषु हिमाचलप्रदेशे जम्मूकश्मीरे च अल्पमध्य हिमपातस्य पूर्वमानं कृतमस्ति। चम्बा कांगड़ा कुल्लू मंडी शिमला किन्नौर लाहौल स्पीति जनपदेषु अतिवृष्टेः हिमपातस्य च संभावना अस्ति। राज्ये मध्यभागे उच्चपर्वतक्षेत्रे अल्पमध्य हिमपातस्य संभावना अस्ति। अग्रिमत्रिदिवसेषु समभूमौ अल्पवृष्टेः मध्यमवृष्टेः संभावना आकल्यते। सानिया मिर्जा रोहन बोपन्ना च अद्य मेलबर्ने ऑस्ट्रेलियन ओपन टेनिस क्रीडा द्वन्द्वे मिश्रित युगलश्रेण्याः उपान्त्यचक्रं प्राप्तवन्तौ। लातवियायाः येलेना ओस्तापेंको स्पेनस्य डेविड वेगा हर्नांडीज इति द्वाभ्यां सह भारतीय युगलस्य क्रीडा द्वन्द्वः आसीत्। परञ्च द्वयोः क्रीडायाः बहिर्गते सति सानिया रोहन बोपन्ना च अन्तिमचत्वारि दलानां समूहे
स्वयमेव प्रवेशम् अद्य गच्छताम् इति वार्ताः।